ब्रह्म वैवर्त पुराणम श्री कृष्ण जन्म खंड पंचाधिक शततमोध्याय रुक्मिन युद्वाहाख्यानम तत्र रुक्मिने सौंदर्य प्रशंसा भीष्मकस्य सुत मंत्री पुरोहिताधिजनान प्रति रुक्मिण्यर्थम वरवर्ण प्रश्नः रुक्मिणी श्रीकृष्णाय देयेति तन्महत्व वर्णनपूर्वकं शतानन्दस्य वचनं तद्वचनतुष्टेन भीष्मकेन कृतो भूरत्नादिदानतः शतानन्दस्य सन्मानः तद्वचनरुष्टस्य रुक्मिणा पितरं प्रति शिशुपालाया कन्या देयेति विप्रकृष्णभत्सनपूर्वकं वचनं सर्वत्रामन्त्रणपत्रिकाप्रेषणं कृष्णाह्वानार्थं भीष्मकेन विप्रद्वारा गूढप्रेषितपत्रिकाया दर्शनेन रामकृष्णोग्रसेनादीनां कुण्डिनयात्रार्थं सज्जता च नारायण उवाच अथ वैदर्भराजेन्द्रो महाबलपराक्रम विदर्भदेशे पुण्याश्च सत्यशीलश्च भीष्मकः राजा नारायणांशश्च दाता च सर्वसंपदां धर्मिष्ठश्च गरीयांश्च वरिष्ठश्चापि पूजितः तस्य कन्या महालक्ष्मी रुक्मिणी योषिताम्बरा अतीव सुन्दरी रम्या रमा रामासु पूजिता नवयौवन सम्पन्ना रत्नाभरणभूषिता सप्तकाञ्चन वर्णाभा तेजसोज्ज्वलिता सती शुद्धसत्त्व स्वरूपा सा सत्यशीला पतिव्रता शांता दांता नितांता चाप्यनंत गुणशालिनी इंद्राणी वरुणानी च चंद्रनारी च रोहिणी कुबेर पत्नी सूर्यस्त्री स्वाहा शांता कलावती अन्यासु रमणीयासु श्रेष्ठा च सुमनोहरा रुक्मिण्या भीष्मकन्यायाः कलां नार्हति षोडशी तां दृष्ट्वा राजराजेन्द्रो बालक्रीडारतां परम् बालां सुशोभां कुर्वन्तीं यता भ्रेषु विधो कलां शरत्पूर्णेन्दुशोभाड्यां शरत्कमललोचनां विवाहयोग्यां युवतीं लज्जानम्राणनां शुभम् सहसा चिन्तितो धर्मो धर्मशीलश्च सुव्रतः सुतां पप्रच्च पुत्रांश ब्राह्मणांश पुरोहितान् कम्बृणोमि सुतार्ध च वराहं प्रवरम्बरम् मणिपुत्रं देवपुत्रं राजेन्द्रसुतमीप्सितम् विवाहयोग्या कन्या मे वर्धमाना मनोहरा शीघ्रं पश्य वरं याज्ञं नवयौवन संस्थितं धर्मशीलं सत्यसंधं नारायण परायणं वेदवेदांग विज्ञं च पंडितं सुंदरं शुभम्
शान्तं दान्तं क्षमाशीलं गुणीनं चिरजीविनं महाकुलप्रसूतं च सर्वत्रैव प्रतिष्ठितं करोषि राजपुत्रं च धृणशास्त्रविशारदम् महारथं प्रतापार्हं रणमूर्ध्नि च सुस्थिरम् करोषि देवपुत्रं च देवं गुणयुतं तथा करोषि मुनिपुत्रं च चतुर्वेदविशारदम् वावदूकं विचारज्ञं सिद्धान्तेषु नितान्तकं नृपेन्द्रवचनं श्रुत्वा तमुवाच मुने सुतः गौतमस्य शतानन्दो वेदवेदाङ्गपारगः आप्तप्रवक्ता विज्ञश्च धर्मी कुलपुरोहितः पृथिव्यां सर्वतत्त्वज्ञो निष्णात सर्वकर्मसु शतानन्द उवाच राजेन्द्रत्वं च धर्मज्ञो धर्मशास्त्रविशारदः प्रवाक्यानं च वेदोक्तं कथयामि निशामय भुवो भारावतरणे स्वयं नारायणो भुवि वसुदेवसुतश्रीमान् परिपूर्णतमप्रभुः विधातुश्च विधाता च ब्रह्मेश शेष वन्दितः ज्योतिस्वरूपपरमो भक्तानुग्रहविग्रहः परमात्मा च सर्वेषां प्राणिनां प्रकृते परः निर्लिप्तश्च निरीहप्तश्च साक्षी च सर्वकर्मणाम् राजेन्द्र तस्मै कन्यां च परिपूर्णतमाय च दत्त्वा यास्यसि गोलोकं पितॄणां शतकैः सह लभस्वारूप्य मुक्तिं च कन्या दत्त्वां परत्र च इहैव सर्वपूज्यश्च भव विश्वगुरोर्गुरुः सर्वस्वं दक्षिणां दत्त्वा महालक्ष्मीं च रुक्मिणीम् समर्पणं कुरु विभो कुरुष्व जन्मखण्डनम् विदाता निकेतो राजन् सम्बन्ध सर्वसम्मतः द्वारकानगरे कृष्णं शीघ्रं प्रस्थापय द्विजम् कृत्वा शुभक्षणं तूर्ण सर्वेषामपि सम्मतम् आनीय परमात्मानं भक्तानुग्रहविग्रहम् ध्यानानुरोधहेतुं च नित्यदेहमनुत्तमम् दृष्टिमात्रात् कुरु नृप स्वजन्म कर्म खण्डनम् यं न जानन्ति चत्वारो वेदासन्तश्च देवताः सिद्धेन्द्राश्च मुनीन्द्राश्च देवा ब्रह्मादयस्तथा ध्यायन्ते ध्यानपूताश्च योगिनो न विदन्ति यम् सरस्वती जडीभूता वेदा शास्त्राणि यानि च सहस्रवक्त्रशेषश्च पञ्चवक्त्र सदाशिवः चतुर्मुखो जगद्धाता कुमारकार्तिकस्तथा ऋषयो मुनयश्चैव भक्ता परमवैष्णवाः
अक्षमा सवनेयस्य ध्यानासाध्यश्च योगिनां बालकोऽहं महाराज तद्गुणं कथयामि किम् शतानन्दवच श्रुत्वा प्रफुल्लवदनो नृपः आनिङ्गनं ददौ तस्मै समुत्थाय जवेन च नानारत्नं मुवर्ण च वस्त्रं च रत्नभूषणम् ददौ तस्मै प्रदानं च प्रसाद सुमुखो नृपः गजेन्द्रतुरगं श्रेष्ठं रथं च मणिनिर्मितम् रत्नसिंहासनं रम्यं धनं च विपुलं तथा भूमिं च सर्वसस्याड्यां शश्वद्वृष्टिकरीं शुभाम् अकृष्टसाध्यां पूज्यं च ग्रामं सर्वप्रशंसितम् एतस्मिन्नन्तरे रुक्मिश्चुकोपनृपनन्दनः कम्पितो धर्मयुक्तश्च रक्तास्यो रक्तलोचनः उवाच पितरं विप्रं सभायामस्तिरस्तदा उत्याय तिष्ठन् पुरतः सर्वेषां च सभासदाम् रुक्मिरुवाच शृणु राजेन्द्रवचनं हितं ततयं प्रशंसितं त्यज वाक्यं भिक्षुकाणां लोभिनां क्रोधिनामहो नर्तकानां च वैश्यानां भट्टानामर्तिनामति कायस्थानां च भिक्षूनाम् असत्यं वचनं सदा घटकानां नाटकानां स्त्रीलुब्धानां च कामिनां दरिद्राणां च मूर्खानां स्तुतिपूर्ववचः सदा निहत्य कालयवनं राजेन्द्रं दूरतो भिया उवायेन महाबाहो लब्धं कृष्णेन तद्धनं द्वारकाया धनी कृष्णो यवनस्य धनेन च जरासन्ध भयेनैव समुद्राभ्यन्तरे गृहे जरासन्ध शतं चैव क्षणेनैव च लीलया क्षमोऽहं हन्तुमेकाकी राज्ञश्चान्यस्य का कथा दुर्वासश्च शिष्योऽहं रणशास्त्रविशारदः ध्रुवं भीष्मक तेनैव विश्वं संहर्तुमीश्वरः मत्समः परशुरामश्च शिशुपालश्च मत्समः सका च बलवाचूरः स्वर्गं जेतुं स चक्षमः महेन्द्रं सघनं जेतुम् अहमीषक्षणेन च जित्वा युद्धे जरासन्धं दुर्बलं योगिनं नृप अहङ्कारयुतकृष्णोऽपीरं स्वं मन्यते धिया यद्यायास्यति मद्ग्रामं विवाहं कर्तुमीप्सितं ध्रुवं प्रस्थापयिष्यामि क्षणेन यममन्दिरम् अहो नन्दस्य वैश्यस्य तस्मै गोरक्षकाय च साक्षाज्जाराय गोपीनां गोपालोच्छिष्टभोजिने करोषि कन्या स्वीकारं देवयोग्यां च रुक्मिणीं दातुमिच्छसि वाक्येन
भिङ्कस्य द्विजस्य च राजेन्द्रबुद्धिनोऽस्येव च नात्वदगलस्य च मा राजपुत्रो मा शूरो मा कुलीनश्च मा शुचिः मा दाता मा धनाढ्यश्च मा योग्यो मा जितेन्द्रियः कन्यां देहि सुपुत्राय शिशुपालाय भूमिप बलेन रुद्रतुष्टाय राजेन्द्रतनयाय च निमन्त्रणं कुरु नृप नानादेश भवान् नृपान् बान्धवांश मुनीन्द्रांश पत्रद्वारा त्वरान्वितः अङ्गं कलिङ्गं मगधं सौराष्ट्रं वल्कलम्बरं राटम्बरेन्द्रम् वङ्गं च गुरुजरट्टिं च पटेरम् महाराष्ट्रं विराटं च मुद्गलं च मुरङ्गकम् भल्लकं गल्लकं कर्व दुर्गं प्रस्थापय द्विजम् धृतकुल्या सहस्रं च मधुकुल्या सहस्रकं दधिकुल्या सहस्रं च दुग्धकुल्या सहस्रकं तैलकुल्या पञ्चशतं गुडकुल्या त्रिलक्षकम् शर्कराणां राशिशतं मिष्टान्नानां चतुर्गुणम् यवगोधूमचूर्णानां पिष्टराशिशतं शतम् ऋतुकानां राशिलक्षम् अन्नानां च चतुर्गुणम् तवां लक्षं छेदनं च हरेणानां द्विलक्षकम् चतुर्लक्षं शशानं च कौर्माणां च तथा कुरु चतुर्लक्षं शशानां च कौर्माणां च तथा कुरु दशलक्षं चागलानां भेटानां तच्च तुर्गुणम् पर्वणे ग्रामदेव्यै च बलिं देहि च भक्तितः एतेषां पक्वमांसं च भोजनार्थ च कारय परिपूर्णव्यञ्जनानां सामग्रीं कुरु भूमिप अत श्रुत्वा च तद्वाक्यं राजेन्द्र सपुरोहितः चकार मन्त्रणां तूर्ण निर्जने मन्त्रिणा सह द्विजं प्रस्थापयामास द्वारकां योग्यमीप्सितं कृत्वा च शुभलग्नं च सर्वेषामभिवाञ्छितम् राजा संभृत संभारो बभूव सत्वरं मृदा निमन्त्रणं च सर्वत्र चकार च सुताज्ञया विप्रस्तु धर्मां संप्राप्य नृपैर्देवैश्च वेष्टिताम् प्रददि पत्रिकां भद्राम् उग्रसेनाय भूभृते प्रफुल्लवदनो राजा श्रुत्वा पत्रं सुमङ्गलम् सुवर्णानां सहस्रं च ब्राह्मणेभ्यो ददौ मुदा द्वन्द्वबिम्बादयामास द्वारकायां च सर्वतः देवान् मुनीन्द्रपांश्चैव ज्ञातिवर्गाश्च बान्धवान् भक्तांश्च भिक्षुकांश्चैव भोजयामास सादरम् श्रीकृष्णस्य सुवेशं च
कारयामास भूपतिः अतीवरम्यमतुलं त्रेषु लोकेषु दुर्लभम्। यात्रां च कारयामास जगतां प्रवरम्बरम् वेदमन्त्रेण रम्येण माहेन्द्रे सुमनोहरे आदौ ब्रह्मारतस्तश्च सावित्र्या सहितो ययौ रतस्यश्च महाहृष्टो भवान्या च भवस्वयम् शेषश्चापि दिनेशश्च गणेशश्चापि कार्तिकः महेन्द्रश्चथा चन्द्रो वरुणपवनस्तथा कुबेरश्च यमो वह्निरीशानोऽपि ययौ मुदा देवानां च त्रिकोट्यश्च मुनीनां षष्टिकोटयः राजेन्द्राणां त्रिलक्षं च श्वेतच्छत्रं त्रिलक्षकम् उग्रसेनो बभौ राजा नक्षत्रेषु यथा शशी ययौ प्रसन्नवदनः कुण्डेनाभिमुखो बली रत्ननिर्माणयानेन बलदेवो महाबलः वसुदेवश्चोद्धवश्च नन्दोक्रोरश्च सात्यकिः गोपाला यादवेन्द्राश्च चन्द्रवंश्याश्च ते ययुः धृतराष्ट्रसुता सर्वे दुर्योधनपुलगमाः युधिष्ठिरस्तथा भीमः फाल्गुनो नकुलस्तथा सहदेवश्च यानैश्च प्रययो पञ्च पाण्डवाः भीष्मो द्रोणश्च कर्णश्चाप्यश्वत्थामा महाबलः कृपाचार्यश्च शकुनिः शल्यश्च प्रययौ मुदा भटानां च त्रिकोट्यश्च विप्राणां शतकोटयः सन्यासिनां सहस्रं च यतीनां ब्रह्मचारिणां द्विसहस्रं जितक्रोधाश्चावधूतास्तथैव च उत्पलानां सहस्रं च सहस्रं पुष्पकारिणां नानाशर्पकराश्चैव विचित्रं चित्रमेव च लक्षं च वाद्यभाण्डानां नर्तकानां च लक्षकम् गन्धर्वाणां गायकानां लक्षमेव तु नारद तत्र कल्पे भक्त्येव गन्धर्वश्चोपबर्हणः पञ्चाशत्कामिनीभिश्च त्वमेव तेषु मध्यगः विद्याधरीणां लक्षं च लक्षमप्सरसां तथा किन्नराणां त्रिलक्षं च गन्धर्वाणां त्रिलक्षकम्। इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे उत्तरार्धे नारायणनारदसंवादे रुक्मिण्युद्वाहे पञ्चाधिकशततमोऽध्यायः।